सर्वमङ्गलप्राप्तवाप्यार्थसिद्ध्यर्थं रुक्मिणी सत्यभामा गोदासं नवनीतकृष्णस्वामिनः पादारवन्दियो कमलालवन्दियो पुष्पाश्रम श्री कृष्णाय नमः। ओं विष्णवे नमः। ओं शङ्कराय नमः। भूतभव्यप्रभुवे नमः। भूतकृते नमः। बाबाय नमः। भूतात्मने नमः। भूतभावाय नमः। परमात्मने नमः। मुक्तानां परमाध्याय नमः। अव्याय नमः। गुरुराय नमः। क्षेत्रज्ञाय नमः। अक्षराय नमः। योगाय नमः। योगदानमित्राय नमः। प्रधानपुरुषेश्वराय नमः। नारदपुरुषे नमः। श्रीमते नमः। सौम्याय नमः। हिरण्मये नमः। भास्करे नमः। आधाराय नमः। धर्माय नमः। रुक्मिणी सत्यभामा प्राणदाय नवनीतकृष्णस्वामिने नमो नमः। आनन्दविलष्टोत्तर शारदादिव्यनामार्चनं సంపూర్ణం. சேவிச்சுக்கோங்க. கொண்டல் வண்ணனை கோலனாகாய் வெண்ணையுண்டவாய் நின்னுள்ளம் கவர்ந்தானை அண்டர் போன நியரங்கன் அமுதனை கண்டகன்கள் மற்றொன்றினை காணாதே சர்வம் நவநீதமயம் நவநீத கிருஷ்ணன் கடாட்சம் என்றும்.